त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणामुभौ बिभर्मि अहमिन्द्राग्नि अहमश्विनामुभौ अहं सोमं द्रष्टारं भूषणं भगं दधामि अहं विष्णुमनुक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय सुन्मते अहं राष्ट्रे संगमये वसूनां चिकितुषीर्मायज्ञानाम् अहं स्वमे पितरमस्य मूर्धर्ममयो निरप्सन्तः समुद्रे य एवं वेद स देवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणतास्मदा तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नासरित्यै ते नमः देवीं वाचमजनयन्तदेवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्वेषमूर्जन् दुहानाधेनुर्वागस्मानुपसुष्टुतैतु कालरात्रिं ब्रह्मस्वां वैष्णवीं स्कन्दमातरम् सरस्वतीमधियं नक्षत्रितरं नमामः पावनां शिवां महालक्ष्मी च विद्महे सरस्वत्यै च धीमहि तन्नो देवी प्रचोदयात् अभिजितरक्षया दुहिता तव तां देवान्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहा मातविश्वाभ्रविघ्नः पुनर्गुहा सकला मायया च पुरशेषा विश्वमादादिविभूतो एषा कुशशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद सोऽग्रं तरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषा द्वादश रुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपाश्च सैषा यातुभाना असुरा रक्षांसि सा च यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिषी कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यम् पापहारिणीं देवीं मुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां संयुक्तं वेदिहोत्र समन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेवाक्षरं ब्रह्मा हृदयः शुद्धचेतसः ध्यायन्ति परमानन्दमया दानाम्बुराशयः वाङ्माया ब्रह्मसूत्रसमन्विताम् सूर्यो वामश्रोत्रबिन्दुसंयुक्ताष्टाङ्गुलीफलः नारायणेन संविश्वो वायुश्चाधरयुक्तः विद्येन वार्णकोर्णः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां राशाङ्कुशधरां सौम्यां वरदाचलहस्तां प्रियत्रां रक्तवसनां भक्तकामधुगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं
महादुर्गाकुसुमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति यस्मादुच्यते अज्ञेया यस्यानन्दो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञानानन्दालक्ष्यानैकानैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवेतोऽहं संसारार्णतारिणीं इदमधर्मशीर्षयोदीते पञ्चाशत्शीर्षामनाति इदमधर्मशीर्षमज्ञानायोच्चां स्थापयति सतलक्षं मदापात्मोच्चा सिद्धिन्न विन्दते सदमष्टोत्तरं चास्य वंशस्य विस्मृतः दशवारं पठेद्यस्तो सद्यं पापी प्रमुच्यते महादुर्गाणि तरति महादेव्या प्रसादतः सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीते तुजे सन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिभायां जप्त्वा देवतासान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमास्मिन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति एवं वेद इत्युपनिषदः